अस्तु चित्रं करोतु आम आम चलतु भवान् आगच्छामि आम चलतु तत्र तत्र अस्ति अस्तु चलतु चलतु भवत्या नाम किम् अस्तु नमो नमः कुशलम् अस्ति वा था मेजामे बढ़िया बढ़िया मुँह मेजामे अपनी भाषा में सीख गया अभी मुँह मजामे नहीं खेल रहा मुँह भी मजामे एक फोटो स्पष्टम् पश्यतु मयं पश्यतु आम् स्पष्टम् इष्टम् अस्पिष्टम् अस्ति अस्तु भवत्याः गृहे कति जनाः सन्ति मम गृहे सप्त जनाः अस्ति सप्त जनाः हा सप्त जनाः अस्तु एषा मम पापती मातुलानी अस्ति अस्तु नमो नमः एषा मम भगिनी अस्ति भगिनी अस्तु एषा एषा भगिनीस्य पुत्री अस्ति अस्तु एषा पापत्याः पितु पितु अस्ति अस्तु अस्तु चले हेलो जलं पीतुं शक्नोमि न पिबतु कुण् जलं पिबतु अस्तु कुतः अहं जानामि कि जलं जलं न जलं जलम् अस्तु पिबतु अस्तु कुतः इतः वामतः आनयतु अस्तु एषः चषका अस्ति अस्तु